विकटलेशोसुदेवाचतु दे मिलमि विक्रमाः सन्तर्षो निरश्च शेषभ्रिपतिरेलपद्मनाभो विकट जयं मा भो मा भो भगतवत्तल गोविन्दोपति कृष्णकेशवो गर्गध्वज वराहोवासश्च नारायणो च पुण्डली क्षण सर्वदे स्तुतो हरि श्रीमशम्भोः सिंह सूत्राकार पुरादो हि भगता पुरुषोत्तर पुत्र प्रिय शान्तो महादीनां वरप्रदः श्रीनिधि सर्वभूतमा भयकृ भयनाश्रीरामो रामभवद्रिश भवभवन्दयैकरोचतः वासो गिरिवासः श्रीगिरिवासः श्रियपतिः अत्युतवानन्तदोविन्दो विष्णोवे कटनायदेवैकश

चारे पटे भोरे सङ्ग्रामेकटे भूतसत्परिशादि भयन्नास्ति कदाचते पुत्रान् निर्तनोदन

बुद्धिमुक्तिपलप्रदमं इश्वरों कई का सोपानमं सर्वबुखेई का शासनमं सर्वेश्वरीय प्रदमं सर्ववामंगलतारमं मायावी परमानं चरकामै कुण्टमनुत्तम रमया ईश्वरि रमयलासमुदते कल्याणाभूतगात्रा कामितात्तदप्रलायि श्रीमद्वेकटराभाय नमः इति श्रीब्रह्माण्डपुराणे गगनसंवादे श्रीङ्कटगिरीमा श्रीमिङ्कटेशष्टकलम्